इति वैनायकन्नाम्नां सहस्रमिदमीरितम्। इदं ब्राह्मे मुहूर्ते यः पठति प्रत्यहन्नरः। करस्थन्तस्य सकलमैहिकामुष्मिकं सुखम्। आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः। मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमभिरूपता। सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता। जगत्संवननौ विश्वसंवादो वेदपाटवम्। सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम्। ओजस्तेजः कुलं शीलं प्रतापो वीर्यमार्यता। ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वासता तथा। धनधान्यादिवृद्धिश्च सकृदस्य जपाद्भवेत्। वश्यं चतुर्विधं विश्वं जपादस्य प्रजायते। राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः। जप्यते यस्य वश्यार्थे सदा सस्तस्य जायते। धर्मार्थकाममोक्षाणामनायासेन साधनम्। शाकिनी डाकिनी रक्ष्यो यक्षग्रहभयापहम्। साम्राज्यसुखदं सर्वसपत्नमदमर्दनं। समस्तकलहध्वंसि दग्धबीजप्ररोहणम्। दुःस्वप्नशमनं क्रुद्ध स्वामिचित्तप्रसादनं। षड्वर्गाष्टमहासिद्धि त्रिकालज्ञानकारणं। परकृत्यप्रशमनं परचक्रप्रमर्दनं। सङ्ग्राममार्गे सवेशामि धमेकं जयावहम्। सर्ववन्ध्यत्वदोषघ्नं गर्भरक्षैककारणं। पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदम्। देशे तत्र न दुर्भिक्ष मीतयो दुरितानि च। न तद्गेहं जहाति श्रीर्यत्रायं जप्यते स्तवः। क्षयकुष्ठप्रमेहार्ष भगन्धरविशूचिकाः। गुल्मं प्लीहा नमशमान मतिसारं महोदरं। कासं श्वासमुदावर्तं शूलं शोफामयोदरं। शिरोरोगं वमिं हिक्कां गण्डमालामरोचकं। वातपित्तकफद्वन्द्व त्रिदोषजनितज्वरम्। आगन्तु विषमं शीतमुष्णै चैकाहिकादिकम्। इत्याद्युक्तमनुक्तं वा रोगदोषादिसम्भवम्। सर्वं प्रशमयत्याशु स्तोत्रस्यास्य सकृज्जपः। प्राप्यतेस्य जपात् सिद्धिः स्त्रीशूद्रैः पतितैरपि। सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये। महागणपते स्तोत्रं सकामः प्रजपन्निदम्। इच्छया सकलान् भोगानुपभुज्येह पार्थिवान्। मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः। चन्द्रेन्द्रभास्करोपेन्द्र ब्रह्मशर्वादिसद्मसु।